गुरुभ्यो नमः। हरिः गणानां गणानां गणपतिं गणपतिं गणानां गणपतिं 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 हवामहे हवामहे गणपतिं गणपतिं हवामहे गणपतिं हवामहे हवामहे गणपतिं गणपतिं हवामहे कविं कविं हवामहे गणपतिं गणपतिं हवामहे कविं गणपतिमिति गणपतिं हवामहे कविं कविं हवामहे हवामहे कविं कवीनां कवीनां कविं हवामहे हवामहे कविं कवीनां कविं कवीनां कवीनां कविं कविं कवीनामुपमश्रवस्तममुपमश्रवस्तमं कवीनां कविं कविं कवीनामुपमश्रवस्तमं कवीनामुपमश्रवस्तममुपमश्रवस्तमं कवीनां कवीनामुपमश्रवस्तमं उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठराजम् ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणस्पत आनो न आपते ब्रह्मणो ब्रह्मणस्पत आनः पत आनो न आपते पत आनः शृण्वन् शृण्वन् न आपते पत आनः शृण्वन् आनाः न शृण्वन् शृण्वन्नो न शृण्वन्नोतिभिरोतिभिः शृण्वन्नो न शृण्वन्नोतिभिः शृण्वन्नोतिभिरोतिभिः शृण्वन् शृण्वन्नोतिभिः सीद सीदोतिभिः शृण्वन् शृण्वन्नोतिभिः सीद ऊतिभिः सीद सीदोतिभिरोतिभिः सीदसादनं सदनं सीदोतिभिरोतिभिः सीदसादनम् ऊतिभिरित्योतिभिः सीदसादनं सदनं सीद सीदसादनम् सदनमिति सदनम् ॐ श्रीमन्महागणाधिपतये नमः। कद्रुद्राय रुद्राय कत्कद्रुद्राय प्रचेतसे प्रचेतसे रुद्राय कत्कद्रुद्राय प्रचेतसे रुद्राय प्रचेतसे प्रचेतसे रुद्राय रुद्राय प्रचेतसे मीढुष्टमाय मीढुस्तमाय प्रचेतसे रुद्राय रुद्राय प्रचेतसे मीढुष्टमाय प्रचेतसे मीढुष्टमाय मीढुस्तमाय प्रचेतसे प्रचेतसे मीढुष्टमाय तव्यासे तव्यासे मीढुस्तमाय प्रचेतसे प्रचेतसे मीढुष्टमाय तव्यासे प्रचेतस इति प्रचेतसे मीढुष्टमाय तव्यासे तव्यासे मीढुस्तमाय मीढुष्टमाय तव्यासे मीढुस्तमायेति मीढुस्तमाय तव्यास इति तव्यासे वोचे मशन्तमं शन्तमं वोचे मा वोचे मशन्तमं हृदे हृदे शन्तमं वोचे मा वोचे मशन्तमं हृदे
शन्तमं हृदे हृदे शन्तमं शन्तमं हृदे शन्तममिति शन्तमं हृदयति हृदे यथा नो नो यथा यथा नो अदितिरदितिर्नो यथा यथा नो अदितिः नो अदितिरदितिर्नो नो अदितिः करत् करदितिर्नो नो अदितिः करत् अदितिः करत् करदितिरदितिः करत् पश्वे पश्वे करदितिरदितिः करत् पश्वे करत् पश्वे पश्वे करत् करत् पश्वे नृभ्यो नृभ्यः पश्वे करत् करत् पश्वे नृभ्याः पश्वे नृभ्यो नृभ्यः पश्वे पश्वे नृभ्यो यथा यथा नृभ्यः पश्वे पश्वे नृभ्यो यथा नृभ्यो यथा यथा नृभ्यो नृभ्यो यथा गवे गवे यथा नृभ्यो नृभ्यो यथा गवे नृभ्ययिति नृभ्याः यथा गवे गवे यथा यथा गवे गवयिति गवे यथा तोकाय तोकाय यथा यथा तोकाय रुद्रियं रुद्रियं तोकाय यथा यथा तोकाय रुद्रियं तोकाय रुद्रियं रुद्रियं तोकाय तोकाय रुद्रियं रुद्रियमिति रुद्रियम् यथा नो नो यथा यथा नो मित्रो मित्रो नो यथा यथा नो मित्रः नो मित्रो मित्रो नो नो मित्रो वरुणो वरुणो मित्रो नो नो मित्रो वरुणः मित्रो वरुणो वरुणो मित्रो मित्रो वरुणो यथा यथा वरुणो मित्रो मित्रो वरुणो यथा वरुणो यथा यथा वरुणो वरुणो यथा रुद्रो रुद्रो यथा वरुणो वरुणो यथा रुद्रः यथा रुद्रो रुद्रो यथा यथा रुद्रश्चिके एतत् चिके एतत् रुद्रो यथा यथा रुद्रश्चिके एतत् रुद्रश्चिके एतत् चिके एतत् रुद्रो रुद्रश्चिके एतत् चिके एतत् चिके एतत् यथा विश्वे विश्वे यथा यथा विश्वे सजोषसः सजोषसो विश्वे यथा यथा विश्वे सजोषसः विश्वे सजोषसः सजोषसो विश्वे विश्वे सजोषसः सजोषस इति स जोषसः गाथपतिं मेधपतिं मेधपतिं गाथपतिं गाथपतिं मेधपतिं रुद्रं रुद्रं मेधपतिं गाथपतिं गाथपतिं मेधपतिं रुद्रं गाथपतिमिति गाथपतिं मेधपतिं रुद्रं रुद्रं मेधपतिं मेधपतिं रुद्रञ्जला आशभेषजञ्जला आशभेषजं रुद्रं मेधपतिं मेधपतिं रुद्रञ्जला आशभेषजं मेधपतिमिति मेधपतिं रुद्रञ्जला आशभेषजञ्जला आशभेषजं रुद्रं रुद्रञ्जला आशभेषजं जला आशभेषजमिति जला आश भेषजम् तच्छञ्योः संयोस्तत्तच्छञ्योः सुम्नम् सुम्नम् संयोस्तत्तच्छञ्योः सुम्नम् संयोः सुम्नम् सुम्नम् संयोः संयोः सुम्नमीमह ईमहे सुम्नम् संयोः संयोः सुम्नमीमहे संयोरिति संयोः सुम्नमीमह ईमहे सुम्नम् सुम्नमीमहे ईमह इति ईमहे शुक्रजीव शुक्रजीव यो यः शुक्रजीव सूर्यः सूर्यः शुक्रजीव यो यः शुक्रजीव सूर्याः शुक्रजीव सूर्यः सूर्यः शुक्रजीव शुक्रजीव सूर्यो हिरण्यमिव हिरण्यमिव सूर्यः शुक्रजीव शुक्रजीव सूर्यो हिरण्यमिव शुक्र इवेति शुक्रः इव
सूर्यो हिरण्यमिव हिरण्यमिव सूर्यस्सूर्यो हिरण्यमिव रोचते रोचते हिरण्यमिव सूर्यस्सूर्यो हिरण्यमिव रोचते हिरण्यमिव रोचते रोचते हिरण्यमिव हिरण्यमिव रोचते हिरण्यमिवेति हिरण्यम् इव रोचत इति रोचते श्रेष्ठो देवानां देवानां श्रेष्ठ श्रेष्ठो देवानां वसुर्वसुर्देवानां श्रेष्ठ श्रेष्ठो देवानां वसुः देवानां वसुर्वसुर्देवानां देवानां वसुः वसुरिति वसुः शन्नो नश्यं शन्नः करति करति नश्यं शन्नः करति नः करति करति नो नः करत्यर्वतेर्वते करति नो नः करत्यर्वते करत्यर्वतेर्वते करति करत्यर्वते सुगं सुगमर्वते करति करत्यर्वते सुगम् अर्वते सुगं सुगमर्वतेर्वते सुगं मेषाय मेषाय सुगमर्वतेर्वते सुगं मेषाय सुगं मेषाय मेषाय सुगं सुगं मेषाय मेष्ये मेष्ये मेषाय सुगं सुगं मेषाय मेष्ये सुगमिति सुगम् मेषाय मेष्ये मेष्ये मेषाय मेषाय मेष्ये मेष्या अयति मेष्ये नृभ्यो नारिभ्यो नारिभ्यो नृभ्यो नृभ्यो नारिभ्यो गवे गवे नारिभ्यो नृभ्यो नृभ्यो नारिभ्यो गवे नृभ्य इति नृभ्याः नारिभ्यो गवे गवे नारिभ्यो नारिभ्यो गवे नारिभ्य इति नारिभ्यः गव इति गवे अस्मे सोम सोमास्मे अस्मे सोम श्रियं श्रियं सोमास्मे अस्मे सोम श्रियम् अस्मे इत्यस्मे सोमश्रियं श्रियं सोम सोमश्रियमध्यधिश्रियं सोम सोमश्रियमधि श्रियमध्यधिश्रियं श्रियमधिनिन्यधिश्रियं श्रियमधिनि अधिनिन्यध्यधि निधेहि धेहिन्यध्यधि निधेहि निधेहि धेहि निधेहि शतस्य शतस्य धेहि निधेहि शतस्य धेहि शतस्य शतस्य धेहि धेहि शतस्य नृणां नृणां शतस्य धेहि धेहि शतस्य नृणां शतस्य नृणां नृणां शतस्य शतस्य नृणां नृणामिति नृणां महिश्रवश्रवो महि महिश्रवस्तु विनृण्णं तु विनृण्णं श्रवो महि महिश्रवस्तु विनृण्णं श्रवस्तु विनृण्णं तु विनृण्णं श्रवश्रवस्तु विनृण्णं तु विनृण्णमिति तु विनृण्णं मानो नो मानः सोम परिबाध सोम परिबाधो नो मानः सोम परिबाधाः न सोम परिबाध सोम परिबाधो नो न सोम परिबाधो मा सोम परिबाधो नो न सोम परिबाधो मा सोम परिबाधो मा सोम परिबाध सोम परिबाधो मारातयोरातयो मा सोम परिबाध सोम परिबाधो मारातयः सोम परिबाध इति सोम परिबाधः मारातयो रातयो मारातयो जुहुरन्त जुहुरन्तारातयो मारातयो जुहुरन्त परातयो जुहुरन्त जुहुरन्तारातयो रातयो जुहुरन्त जुहुरन्तेति जुहुरन्त आनो न आन इन्द्रविन्दो न आन इन्दो न इन्दविन्दो नो न इन्दो वाजे वाज इन्दो नो न इन्दो वाजे इन्दो
बाजे बाज इंद बिंदो बाजे भज भज बाज इंद बिंदो बाजे भज इंदो इति इंदो बाजे भज भज बाजे भज भजेति भज यास्ते तेजायास्ते प्रजाः प्रजास्तेजायास्ते प्रजाः ते प्रजाः प्रजास्ते ते प्रजा अमृतस्यामृतस्य प्रजास्ते ते प्रजा अमृतस्य प्रजा अमृतस्यामृतस्य प्रजाः प्रजा अमृतस्य परस्मिन् परस्मिन् अमृतस्य प्रजाः प्रजा अमृतस्य परस्मिन् प्रजा इति प्रजाः अमृतस्य परस्मिन् परस्मिन् अमृतस्यामृतस्य परस्मिन् धामन् धामन् परस्मिन् अमृतस्यामृतस्य परस्मिन् धामन् परस्मिन् धामन् धामन् परस्मिन् परस्मिन् धामन् ऋतस्य ऋतस्य धामन् परस्मिन् परस्मिन् धामन् ऋतस्य धामन् ऋतस्य ऋतस्य धामन् धामन् ऋतस्य ऋतस्येत्युतस्य मूर्धानाभानाभा मूर्धा मूर्धानाभा सोम सोमनाभा मूर्धा मूर्धानाभा सोम नाभा सोम सोमनाभानाभा सोम वेनो वेनः सोमनाभानाभा सोम वेनः सोम वेनो वेनः सोम सोम वेन आभूषन्तीराभूषन्तीर्वेनः सोम सोम वेन आभूषन्तीः वेन आभूषन्तीराभूषन्तीर्वेनो वेन आभूषन्तीः सोम सोमाभूषन्तीर्वेनो वेन आभूषन्तीः सोम आभूषन्तीः सोम सोमाभूषन्तीराभूषन्तीः सोम वेदो वेदः सोमाभूषन्तीराभूषन्तीः सोम वेदः आभूषन्तीरित्याभूषन्तीः सोम वेदो वेदः सोम सोम वेदः वेद इति वेदः रुद्राय तवसे एकवर्दिने तपसे एकवर्दिने एकवर्दिने तपसे ए तपसे एकवर्दिने क्षयद्वीराज क्षयद्वीराजकवर्दिने तपसे ए तपसे एकवर्दिने क्षयद्वीराज कपर्दिने क्षयद्वीराज क्षयद्वीराजकवर्दिने एकवर्दिने क्षयद्वीराज प्रक्षयद्वीराजकवर्दिने एकवर्दिने क्षयद्वीराज क्षयद्वीराज प्रक्षयद्वीराज क्षयद्वीराज प्रभारामहे भरामहे प्रक्षयद्वीराज क्षयद्वीराज प्रभारामहे क्षयद्वीराजेति क्षयत् वीराज प्रभारामहे भरामहे प्रभारामहे मतीर्मतीर्भारामहे प्रभारामहे मतीः भरामहे मतीर्मतीर्भरामहे भरामहे मतीः मतीरिति मतीः यथाशंशं यथा यथा शमसदसच्छं यथा यथा शमसत् शमसदसच्छं शमसद्विपदे द्विपदे सच्छं शमसद्विपदे
असद्विपदे द्विपदे सदसद्विपदे चतुष्पदे चतुःपदे द्विपदे सदसद्विपदे चतुष्पदे द्विपदे चतुष्पदे चतुःपदे द्विपदे द्विपदे चतुष्पदे विश्वं विश्वं चतुःपदे द्विपदे द्विपदे चतुष्पदे विश्वं द्विपदगिति द्विपदे चतुष्पदे विश्वं विश्वं चतुःपदे चतुष्पदे विश्वं पुष्टं पुष्टं विश्वं चतुःपदे विश्वं पुष्टं चतुःपदगिति चतुः पदे विश्वं पुष्टं पुष्टं विश्वं विश्वं पुष्टं ग्रामे ग्रामे पुष्टं विश्वं विश्वं पुष्टं ग्रामे पुष्टं ग्रामे ग्रामे पुष्टं पुष्टं ग्रामे अस्मिन्नस्मिन् ग्रामे पुष्टं पुष्टं ग्रामे अस्मिन् ग्रामे अस्मिन्नस्मिन् ग्रामे ग्रामे अस्मिन्ननातुरमनातुरमस्मिन् ग्रामे ग्रामे अस्मिन्ननातुरम् अस्मिन्ननातुरमनातुरमस्मिन्नस्मिन्ननातुरम् अनातुरमित्यनातुरम् मृळानो नो मृळ मृळानो रुद्र रुद्र नो मृळ मृळानो रुद्र नो रुद्र रुद्र नो नो रुद्रोतोत रुद्र नो नो रुद्रोत रुद्रोतोत रुद्र रुद्रोत नो न उत रुद्र रुद्रोतनाः उत नो न उतोत नो मयो मयो न उतोत नो मयाः नो मयो मयो नो नो मयस्कृधि कृधि मयो नो नो मयस्कृधि मयस्कृधि कृधि मयो मयस्कृधि क्षयद्वीराय क्षयद्वीराय कृधि मयो मयस्कृधि क्षयद्वीराय कृधि क्षयद्वीराय क्षयद्वीराय कृधि कृधि क्षयद्वीराय नमसा नमसा क्षयद्वीराय कृधि कृधि क्षयद्वीराय नमसा क्षयद्वीराय नमसा नमसा क्षयद्वीराय क्षयद्वीराय नमसा विधेम विधेम नमसा क्षयद्वीराय क्षयद्वीराय नमसा विधेम क्षयद्वीरायेति क्षयत् वीराय नमसा विधेम विधेम नमसा नमसा विधेमते ते विधेम नमसा नमसा विधेमते विधेमते ते विधेम विधेमते त इति हि ते गच्छं संयद्गच्छं च तशंयद्गच्छं च शं च तशं संचयोर्योश्च शं संचयोः तयोर्योश्च तयोश्च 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 योश्च तयोर्योश्च मनुर्मनुश्च योर्योश्च मनुः चमनुर्मनुश्च चमनुराये च आये जे मनुश्च चमनुराये जे मनुराये च आये जे मनुर्मनुराये जे पिता पिता ये जे मनुर्मनुराये जे पिता आये जे पिता पिता ये च आये जे पिता तत्तत्पिता ये च आये जे पिता तत् आये जगित्या ये जे पिता तत्तत् पिता पिता तदश्यामा श्याम तत्पिता पिता तदश्यामा तदश्यामा श्याम तत्तदश्यामतवतवा श्याम तत्तदश्यामतव अश्यामतवतवामा श्यामा श्यामतव रुद्र रुद्रतवा श्यामा श्यामतव रुद्र तव रुद्र रुद्र तव तव रुद्र प्रणीतिषु प्रणीतिषु रुद्र तव तव रुद्र प्रणीतिषु रुद्र प्रणीतिषु प्रणीतिषु रुद्र रुद्र प्रणीतिषु प्रणीतिष्यति प्रणीतिषु अश्याम ते ते श्यामा श्याम ते सुमतिं सुमतिं ते श्यामा श्याम ते सुमतिं ते सुमतिं सुमतिं ते ते सुमतिं देवयज्ञया देवयज्ञया सुमतिं ते ते सुमतिं देवयज्ञया सुम
सुमतिन्द्रेव यज्ञया देव यज्ञया सुमतिं सुमतिन्द्रेव यज्ञया क्षयद्वीरस्य क्षयद्वीरस्य देव यज्ञया सुमतिं सुमतिन्द्रेव यज्ञया क्षयद्वीरस्य सुमतिमिति सुमतिं देवयज्ञया क्षयद्वीरस्य क्षयद्वीरस्य देवयज्ञया देवयज्ञया क्षयद्वीरस्य तव तव क्षयद्वीरस्य देवयज्ञया देवयज्ञया क्षयद्वीरस्य तव देवयज्ञेति देवयज्ञया क्षयद्वीरस्य तव तव क्षयद्वीरस्य क्षयद्वीरस्य तव रुद्र रुद्र तव क्षयद्वीरस्य क्षयद्वीरस्य तव रुद्र क्षयद्वीरस्येति क्षयत् वीरस्य तव रुद्र रुद्र तव तव रुद्रमीढ्वो मीढ्वो रुद्र तव तव रुद्रमीढ्वः रुद्रमीढ्वो मीढ्वो रुद्र रुद्रमीढ्वः मीढ इति मीढः सुम्नायन्निद्विषो विषयित्सुम्नायन्निद्विषाः सुम्नायन्निति सुम्नायन् विद्विषो विष इति द्विषो अस्माकमस्माकं विष इति द्विषो अस्माकम् विशो अस्माकमस्माकं विशो विशो अस्माकमाचारचरास्माकं विशो विशो अस्माकमाचार अस्माकमाचारचरास्माकमस्माकमाचरारिष्टवीरा अरिष्टवीराश्चरास्माकमस्माकमाचरारिष्टवीराः आचार चरारिष्टवीरा अरिष्टवीराश्चरचरारिष्टवीरा जुहवाम जुहवामारिष्टवीराश्चरचरारिष्टवीरा जुहवाम अरिष्टवीरा जुहवाम जुहवामारिष्टवीरा अरिष्टवीरा जुहवाम ते ते जुहवामारिष्टवीरा अरिष्टवीरा जुहवाम ते अरिष्टवीरा इत्यरिष्टवीराः जुहवामते ते जुहवाम जुहवामते हविर्हविस्ते जुहवाम जुहवामते हविः ते हविर्हविस्ते ते हविः हविरिति हविः त्वेषं वयं वयं त्वेषं त्वेषं वयं रुद्रं रुद्रं वयं त्वेषं त्वेषं वयं रुद्रं वयं रुद्रं रुद्रं वयं वयं रुद्रं यज्ञसाधं यज्ञसाधं रुद्रं वयं वयं रुद्रं यज्ञसाधं रुद्रं यज्ञसाधैः यज्ञसाधं रुद्रं रुद्रं यज्ञसाधं वङ्कुं वङ्कुं यज्ञसाधं रुद्रं रुद्रं यज्ञसाधं वङ्कुं यज्ञसाधं वङ्कुं वङ्कुं यज्ञसाधैः यज्ञसाधं वङ्कुं कविं कविं वङ्कुं यज्ञसाधैः यज्ञसाधं वङ्कुं कविं यज्ञसाधमिति यज्ञसाधं वङ्कुं कविं कविं वङ्कुं वङ्कुं कविमवसे वासे कविं वङ्कुं वङ्कुं कविमवासे कविमवसे वासे कविं कविमवासे निन्यवासे कविं कविमवासे नि अवासे निन्यवसे वासे निह्वयामहे ह्वयामहे न्यवसे वासे निह्वयामहे निह्वयामहे ह्वयामहे निह्वयामहे क्वयामः इति क्वयामहे आरे अस्मदस्मदार आरे अस्मद्दैव्यं दैव्यमस्मदार आरे अस्मद्दैव्यम् अस्मद्दैव्यं दैव्यमस्मदस्मद्दैव्यं हेळो हेळो दैव्यमस्मदस्मद्दैव्यं हेळाः दैव्यं हेळो हेळो दैव्यं दैव्यं हेळो अस्य तस्य तु हेळो दैव्यं दैव्यं हेळो अस्य तु हेळो अस्य तस्य तु हेळो हेळो अस्य तु सुमतिं सुमतिमस्य तु हेळो हेळो अस्य तु सुमतिम् अस्य तु सुमतिं सुमतिमस्य तस्य तु सुमतिमिति सुमतिमस्य तस्य तु सुमतिमिति सुमतिमिदित्सु मतिं सुमतिमिद्वयं वयमित्सु मतिं सुमतिमिद्वयम्
सुमतिमिति सुमतिम् इद्वयम् वयमिति द्वयमस्यास्य वयमिति द्वयमस्य वयमस्यास्य वयम् वयमस्या वृणीमहे वृणीमः अस्य वयम् वयमस्या वृणीमहे अस्या वृणीमहे वृणीमः अस्यास्य वृणीमहे आवृणीमहे वृणीमः इति वृणीमहे दिवो वराहं वराहं दिवो दिवो वराहमरुषमरुषं वराहं दिवो दिवो वराहमरुषं वराहमरुषमरुषं वराहं वराहमरुषङ्कपर्दिनं कपर्दिनमरुषं वराहं वराहमरुषङ्कपर्दिनम् अरुशङ्कपर्दिनङ्कपर्दिनमरुषमरुषङ्कपर्दिनम् केशं केशङ्कपर्दिनमरुषमरुषङ्कपर्दिनम् त्वेषम् कपर्दिनम् त्वेषम् त्वेषङ्कपर्दिनङ्कपर्दिनम् त्वेषम् रूपम् रूपम् त्वेषङ्कपर्दिनङ्कपर्दिनम् त्वेषम् रूपम् त्वेषम् रूपम् रूपम् त्वेषम् त्वेषम् रूपम् नमसा नमसा रूपम् त्वेषम् त्वेषम् रूपम् नमसा रूपम् नमसा नमसा रूपम् रूपम् नमसानि नमसा रूपम् रूपम् नमसानि नमसानि नमसा नमसानि ह्वयामहे ह्वयामहे नमसा नमसानि ह्वयामहे निह्वयामहे ह्वयामहे निह्वयामहे ह्वयामः इति ह्वयामहे हस्ते बिभ्रद्बिभ्रद्धस्ते हस्ते बिभ्रद्भेषजाभे एषजा बिभ्रद्धस्ते हस्ते बिभ्रद्भेषजा बिभ्रद्भेषजाभे एषजा बिभ्रद्बिभ्रद्भेषजा वार्याणि वार्याणि भेषजा बिभ्रद्बिभ्रद्भेषजा वार्याणि भेषजा वार्याणि वार्याणि भेषजा भेषजा वार्याणि शर्म शर्म वार्याणि भेषजा भेषजा वार्याणि शर्म वार्याणि शर्म शर्म वार्याणि वार्याणि शर्म वर्म वर्म शर्म वार्याणि वार्याणि शर्म वर्म शर्म वर्म वर्म शर्म शर्म वर्म छर्दिश्छर्दिर्वर्म शर्म शर्म वर्म छर्दिः वर्म छर्दिश्छर्दिर्वर्म वर्म छर्दिरस्मभ्रमस्मभ्यं छर्दिर्वर्म वर्म छर्दिरस्मभ्यं छर्दिरस्मभ्रमस्मभ्यं छर्दिश्छर्दिरस्मभ्यं यं सद्यं सदस्मभ्यं छर्दिश्छर्दिरस्मभ्यं यं सते अस्मभ्यैः यं सद्यं सदस्मभ्यमस्मभ्यैः यं सत् यं सदिति यं सत् इदं पित्रे पित्र इदमिदं पित्रे मरुतां मरुतां पित्र इदमिदं पित्रे मरुतां पित्रे मरुतां मरुतां पित्रे पित्रे मरुतामुच्यत उच्यते मरुतां पित्रे पित्रे मरुतामुच्यते मरुतामुच्यत उच्यते मरुताम् मरुतामुच्यते वचो वच उच्यते मरुताम् मरुतामुच्यते वचाः उच्यते वचो वच उच्यत उच्यते वचः स्वादो स्वादोर्वच उच्यत उच्यते वचः स्वादोः वचः स्वादो स्वादोर्वचो वचः स्वादो स्वादीयस्वादीयस्वादोर्वचो वचः स्वादो स्वादीयः स्वादो स्वादीयस्वादीयस्वादो स्वादो स्वादीयो रुद्राय रुद्राय स्वादीयस्वादो स्वादो स्वादीयो रुद्राय स्वादीयो रुद्राय रुद्राय स्वादीय स्वादीयो रुद्राय वर्धनं वर्धनं रुद्राय स्वादीय स्वादीयो रुद्राय वर्धनं
रुद्राय वर्धनम् वर्धनम् रुद्राय रुद्राय वर्धनम् वर्धनमिति वर्धनम् रास्वाचचरास्वरास्वाचनो नश्चरास्वरास्वाचनः चनो नश्चनो अमृतामृतनश्चनो अमृत नो अमृतामृतनो नो अमृतमर्तभोजनम् मर्तभोजनमृतनो नो अमृतमर्तभोजनम् अमृतमर्तभोजनम् मर्तभोजनमृतामृतमर्तभोजनम् त्मने त्मने मर्तभोजनमृतामृतमर्तभोजनम् त्मने मर्तभोजनम् त्मने त्मने मर्तभोजनम् मर्तभोजनम् त्मने तोकाय तोकाय त्मने मर्तभोजनम् मर्तभोजनम् त्मने तोकाय मर्तभोजनमिति मर्तभोजनम् त्मने तोकाय तोकाय त्मने त्मने तोकायतनयायतनयाय तोकाय त्मने त्मने तोकायतनयाय तोकायतनयायतनयाय तोकाय तोकायतनयाय मृळ मृळतनयाय तोकाय तोकायतनयाय मृळ तनयाय मृळ मृळतनयायतनयाय मृळ मृळेति मृळ मानो नो मामानो महान्तम् महान्तम् नो मामानो महान्तम् नो महान्तम् महान्तम् नो नो महान्तमुतोत महान्तम् नो नो महान्तमुत महान्तमुतोत महान्तम् महान्तमुत मामोत महान्तम् महान्तमुतमा उत मामोतोतमानो नो मोतोतमानाः मानो नो मामानो अर्भकमर्भकन्नो मामानो अर्भकम् नो अर्भकमर्भकन्नो नो अर्भकम् मामार्भकन्नो नो अर्भकम् मा अर्भकम् मामार्भकमर्भकम् मानो नो मार्भकमर्भकम् मानाः मानो नो मामा न उक्षन्तमुक्षन्तम् नो मामा न उक्षन्तम् न उक्षन्तमुक्षन्तम् नो न उक्षन्तमुतोतोक्षन्तम् नो न उक्षन्तमुत उक्षन्तमुतोतोक्षन्तमुक्षन्तमुत मामोतोक्षन्तमुक्षन्तमुतमा उत मामोतोतमानो नो मोतोतमानाः मानो नो मामान मुक्षितमुक्षितम् नो मामान मुक्षितम् मुक्षितमुक्षितम् नो न मुक्षितम् मुक्षितमित्युक्षितम् मानो नो मामानो वधीर्वधीर्नो मामानो वधीः नो वधीर्वधीर्नो नो वधीः पितरम् पितरम् वधीर्नो नो वधीः पितरम् वधीः पितरम् पितरम् वधीर्वधीः पितरम् मामा पितरम् वधीर्वधीः पितरम् मा पितरम् मामा पितरम् पितरम् मोतोतमा पितरम् पितरम् मोद मोतोतमा मोत मातरम् मातरमुतमा मोत मातरम् उत मातरम् मातरमुतोत मातरम् मामा मातरमुतोत मातरम् मा मातरम् मामा मातरम् मातरम् मानो नो मा मातरम् मातरम् मानाः मानो नो मामानः प्रियाः प्रिया नो मामानः प्रियाः नः प्रियाः प्रिया नो नः प्रियास्तन्वस्तन्वः प्रिया नो नः प्रियास्तन्वाः प्रियास्तन्वस्तन्वः प्रियाः प्रियास्तन्वो रुद्र रुद्रतन्वः प्रियाः प्रियास्तन्वो रुद्र तन्वो रुद्र रुद्रतन्वस्तन्वो रुद्ररीरिषो रिरिषो रुद्रतन्वस्तन्वो रुद्ररीरिषः रुद्ररीरिषो रिरिषो रुद्र रुद्ररीरिषः रिरिष इति रिरिषः मानो नो मामानस्तोके तोके नो मामानस्तोके नस्तोके तोके नो नस्तोके तनाजे तनाजे तोके नो नस्तोके तनाजे
तोकेतनाये तोके तोकेतनाये मा मातनाये तोके तोकेतनाये मा तनाये मा मातनाये तनाये मा नो नो मातनाये तनाये मानाः मानो नो मामाना आया वायो नो मामाना आयो न आया वायो नो न आयो मामायो नो न आयो मा आयो मामाया वायो मानो नो माया वायो मानाः मानो नो मामानो गोषु गोषु नो मामानो गोषु नो गोषु गोषु नो नो गोषु मामा गोषु नो नो गोषु मा गोषु मामा गोषु गोषु मानो नो मा गोषु गोषु मानाः मानो नो मामानो अश्वेष्वश्वेषु नो मामानो अश्वेषु नो अश्वेष्वश्वेषु नो नो अश्वेषु रीरिषो रीरिषोऽश्वेषु नो नो अश्वेषु रीरिषः अश्वेषु रीरिषो रीरिषोऽश्वेष्वश्वेषु रीरिषः रीरिष इति रीरिषः वीरान् मा वीरान् वीरान् मानो नो मा वीरान् वीरान् मानाः मानो नो मा मानो रुद्र रुद्र नो मा मानो रुद्र नो रुद्र रुद्र नो नो रुद्र भावितो भावितो रुद्र नो नो रुद्र भावितः रुद्र भावितो भावितो रुद्र रुद्र भावितो बधिर्बधिर्भावितो रुद्र रुद्र भावितो बधीः भावितो बधिर्बधिर्भावितो भावितो बधिर्हविष्मन्तो हविष्मन्तो बधिर्भावितो भावितो बधिर्हविष्मन्तः बधिर्हविष्मन्तो हविष्मन्तो बधिर्बधिर्हविष्मन्तः सदं सदं हविष्मन्तो बधिर्बधिर्हविष्मन्तः सदम् हविष्मन्तः सदं सदं हविष्मन्तो हविष्मन्तः सदमिति सदं हविष्मन्तो हविष्मन्तः सदमिति सदमिति सदं सदमित्वात् सदं सदमित्वा त्वेदित्वा हवामहे हवामहे त्वेदित्वा हवामहे त्वा हवामहे हवामहे त्वा हवामहे हवामः इति हवामहे उपतेत उपोपते स्तोमान् स्तोमान्त उपोपते स्तोमान् ते स्तोमान् स्तोमान्ते ते स्तोमान् पशुपायिव पशुपायिव स्तोमान्ते ते स्तोमान् पशुपायिव स्तोमान् पशुपायिव पशुपायिव स्तोमान् स्तोमान् पशुपायिवाकरमकरम पशुपायिव स्तोमान् स्तोमान् पशुपायिवाकरम् पशुपायिवाकरमकरमापशुपायिव पशुपायिवाकरम् रास्वरास्वाकरमापशुपायिव पशुपायिवाकरम् रास्व पशुपायिवेति पशुपाः इव आकरम् अकरम् रास्वरास्वाकरमकरम् रास्वापितः पिता रास्वाकरमकरम् रास्वापितः रास्वापितः पिता रास्वरास्वापितर्मरुताम् मरुताम् पिता रास्वरास्वापितर्मरुताम् पितर्मरुताम् मरुताम् पितः पितर्मरुताम् सुन्दम् सुन्दम् मरुताम् पितः पितर्मरुताम् सुन्दम् मरुताम् सुन्दम् सुन्दम् मरुताम् मरुताम् सुन्दमस्मे अस्मे सुन्दम् मरुताम् मरुताम् सुन्दमस्मे सुन्दमस्मे अस्मे सुन्दम् सुन्दमस्मे अस्मे इत्यस्मे भद्राहि भद्रा भद्राहिते एते हि भद्रा भद्राहिते हिते एते हि हिते सुमतिः सुमतिस्ते हि हिते सुमतिः
ते सुमतिस्सु मतिस्ते ते सुमतिर्मृळयत्त मृळयत्त मा सुमतिस्ते ते सुमतिर्मृळयत्त मा सुमतिर्मृळयत्त मा मृळयत्त मा सुमतिस्सु मतिर्मृळयत्त माथ छ मृळयत्त मा सुमतिस्सु मतिर्मृळयत्त माथ सुमतिरिति सुमतिः मृळयत्तमाथ च मृळयत्त मा मृळयत्तमाथ वयम् वयमथ मृळयत्त मा मृळयत्तमाथ वयम् मृळयत्तमेति मृळयत्त मा तथा वयम् वयमथाथ वयमवो वो वयमथाथ वयमवाः वयमवो वो वयम् वयमव इति दवो वयम् वयमव इति अवैति दवो वैत्ते त इदवो वैत्ते इत्ते त इदित्ते वृणीमहे त इदित्ते वृणीमहे ते वृणीमहे ते वृणीमहे वृणीमह इति वृणीमहे आरेते त आर आरेते गोघ्नं गोघ्नन्त आर आरेते गोघ्नं ते गोघ्नं गोघ्नन्ते ते गोघ्नमुतोत गोघ्नन्ते ते गोघ्नमुत गोघ्नमुतोत गोघ्नं गोघ्नमुत पूरुषघ्नं पूरुषघ्नमुत गोघ्नं गोघ्नमुत पूरुषघ्नं गोघ्नमिति गोघ्नं उत पूरुषघ्नं पूरुषघ्नमुतोत पूरुषघ्नं क्षयद्वीर क्षयद्वीर पुरुषघ्नमुतोत पूरुषघ्नं क्षयद्वीर पुरुषघ्नं क्षयद्वीर क्षयद्वीर पुरुषघ्नं पूरुषघ्नं क्षयद्वीर सुम्नं सुम्नं क्षयद्वीर पुरुषघ्नं पूरुषघ्नं क्षयद्वीर सुम्नं पुरुषघ्नमिति पुरुषघ्नं क्षयद्वीर सुम्नं सुम्नं क्षयद्वीर क्षयद्वीर सुम्नमस्मे अस्मे सुम्नं क्षयद्वीर क्षयद्वीर सुम्नमस्मे क्षयद्वीरे क्षयत् वीर सुम्नमस्मे अस्मे सुम्नं सुम्नमस्मे ते स्मे सुम्नं सुम्नमस्मे ते अस्मे ते तेऽस्मे अस्मे ते अस्तस्तु तेऽस्मे अस्मे ते अस्तु अस्मे इत्यस्मे ते अस्तस्तु ते अस्तु अस्मित्यस्तु मृळा च मृळ मृळा च नो नश्च मृळ मृळा च नः च नो नश्च च नो अध्यधि नश्च च नो अधि नो अध्यधि नो नो अधि चचाधि नो नो अधि च अधि चचाध्यधि च ब्रूहि ब्रूहि चाध्यधि च ब्रूहि च ब्रूहि ब्रूहि च ब्रूहि देव देव ब्रूहि च ब्रूहि देव ब्रूहि देव देव ब्रूहि ब्रूहि देवाधाध देव ब्रूहि ब्रूहि देवाध देवाधाध देव देवाधा चचाध देव देवाधा च अधा चचाधाधा च नो नश्चाधाधा च नः च नो नश्च च नः शर्म शर्म नश्च च नः शर्म नः शर्म शर्म नो नः शर्म यच्छ यच्छ शर्म नो नः शर्म यच्छ शर्म यच्छ यच्छ शर्म शर्म यच्छ द्विवरः द्विवरः यच्छ शर्म शर्म यच्छ द्विवरः यच्छ द्विवरः द्विवरः यच्छ यच्छ द्विवरः द्विवरः इति द्विवरः अवो चाम नमो नमो वो ओ चामा वो ओ चाम नमो ओ अस्मा अस्मै नमो वो ओ चामा वो ओ चाम नमो ओ अस्मै नमो ओ अस्मा अस्मै नमो नमो ओ अस्मा अवस्यवो ओ वस्यवो अस्मै नमो नमो ओ अस्मा अवस्यवाः अस्मा अवस्यवो अवस्यवो अस्मा अस्मा अवस्यव शृणोतु शृणोत्वावस्यवो अस्मा अस्मा अवस्यव शृणोतु अवस्यव शृणोतु शृणोत्वावस्यवो अवस्यव शृणोतु नो न शृणोत्वावस्यवो अवस्यव शृणोतु नः शृणोतु नो न शृणोतु शृणोतु नो हवं हवन्न शृणोतु शृणोतु नो हवम्
नो हवं हवन् नो नो हवं रुद्रो रुद्रो हवन् नो नो हवं रुद्रः हवं रुद्रो रुद्रो हवं हवं रुद्रो मरुत्वान् मरुत्वान् रुद्रो हवं हवं रुद्रो मरुत्वान् रुद्रो मरुत्वान् मरुत्वान् रुद्रो रुद्रो मरुत्वान् मरुत्वानिति मरुत्वान् तन्नो मित्रो वरुणो मामहन्तामदीतः सिन्धुः पृथिवी उदद्यौः आते पितः पितस्त आते पितः ते पितः पितस्ते ते पितर्मरुतां मरुतां पितस्ते ते पितर्मरुतां पितर्मरुतां मरुतां पितः पितर्मरुतां सुन्दं सुन्दं मरुतां पितः पितर्मरुतां सुन्दं मरुतां सुन्दं सुन्दं मरुतां मरुतां सुन्दमेत्वेतु सुन्दं मरुतां मरुतां सुन्दमेतु सुन्दमेत्वेतु सुन्दं सुन्दमेतु मामयितु सुन्दं सुन्दमेतु मातु मामयि द्वे हेतु मानो नो मयि त्वे हेतु मानाः मानो नो मानः सूर्यस्य सूर्यस्य नो मानः सूर्यस्य नः सूर्यस्य सूर्यस्य नो नः सूर्यस्य सन्दृशः सन्दृशः सूर्यस्य नो नः सूर्यस्य सन्दृशाः सूर्यस्य सन्दृशः सन्दृशः सूर्यस्य सूर्यस्य सन्दृशो ओजुयोथा युयोथा सन्दृशः सूर्यस्य सूर्यस्य सन्दृशो ओजुयोथाः सन्दृशो ओजुयोथा युयोथा सन्दृशः सन्दृशो ओजुयोथाः सन्दृश इति सन्दृशाः युयोथा इति युयोथाः अभिनो नोऽभ्या अभिनो वीरो वीरो नोऽभ्या अभिनो वीरः नो वीरो वीरो नो नो वीरो अर्वत्यर्वति वीरो नो नो वीरो अर्वति वीरो अर्वत्यर्वति वीरो वीरो अर्वति क्षमेत क्षमेतार्वति वीरो वीरो अर्वति क्षमेत अर्वति क्षमेत क्षमेतार्वत्यर्वति क्षमेत प्रक्षमेतार्वत्यर्वति क्षमेत प्र क्षमेत प्रक्षमेत क्षमेत प्रजायेमहि जायेमहि प्रक्षमेत क्षमेत प्रजायेमहि प्रजायेमहि जायेमहि प्रजायेमहि रुद्र रुद्र जायेमहि प्रजायेमहि रुद्र जायेमहि रुद्र रुद्र जायेमहि जायेमहि रुद्र प्रजाभिः प्रजाभिः रुद्र जायेमहि जायेमहि रुद्र प्रजाभिः रुद्र प्रजाभिः प्रजाभिः रुद्र रुद्र प्रजाभिः प्रजाभिरिति प्रजाभिः त्वादत्तेभिरुद्र रुद्रत्वादत्तेभिस्तादत्तेभिः रुद्रशन्तामेभिश्चन्तामेभिः रुद्रत्वादत्तेभिस्तादत्तेभिः रुद्रशन्तामेभिः त्वादत्तेभिरिति त्वादत्तेभिः रुद्रशन्तामेभिश्चन्तामेभिः रुद्ररुद्रशन्तामेभिः शतं शतं शन्तामेभिः रुद्ररुद्रशन्तामेभिः शतम् शन्तामेभिः शतं शतं शन्तामेभिः शन्तामेभिः शतं हिमा हिमाः शतं शन्तामेभिः शन्तामेभिः शतं हिमाः शन्तामेभिरिति शन्तामेभिः शतं हिमा हिमाः शतं शतं हिमा अशीयाशीय हिमाः शतं शतं हिमा अशीय हिमा अशीयाशीय हिमा हिमा अशीय भेषदेभिर्भेषदेभिरशीय हिमा हिमा अशीय भेषदेभिः अशीय भेषदेभिर्भेषदेभिरशीयाशीय भेषदेभिः भेषदेभिरिति भेषदेभिः
अस्मदस्मद्दिव्या अस्मद्वेषो द्वेषोऽस्मद्दिव्या अस्मद्वेषाः अस्मद्वेषो द्वेषोऽस्मदस्मद्वेषोः वितरं वितरं द्वेषोऽस्मदस्मद्वेषोः वितरम् द्वेषो अवितरं वितरं द्वेषो द्वेषो अवितरं विवितरं द्वेषो द्वेषो वितरं वि वितरं विवितरं वितरं यं होम हो वितरं वितरं यं हः वितरमिति वितरं यं होम हो विव्यं हो विव्यं हो विव्यं हो वि अम् होविव्यम् होम् होव्यमी वा अमी वाव्यम् होम् होव्यमी वा व्यमी वा अमी वाव्यमी वाश्चातयस्व चातयस्वामी वाव्यमी वाश्चातयस्व अमी वाश्चातयस्व चातयस्वामी वा अमी वाश्चातयस्वाविषूचेर्विषूचेश्चातयस्वामी वा अमी वाश्चातयस्वाविषूचेः चातयस्वाविषूचेर्विषूचेश्चातयस्व चातयस्वाविषूचेः विषूचीरिति विषूचीः श्रेष्ठः जातस्य जातस्य श्रेष्ठश्रेष्ठो जातस्य रुद्ररुद्रजातस्य श्रेष्ठश्रेष्ठो जातस्य रुद्र जातस्य रुद्ररुद्रजातस्य जातस्य रुद्रश्रिया श्रिया रुद्रजातस्य जातस्य रुद्रश्रिया रुद्रश्रिया श्रिया रुद्ररुद्रश्रियास्य श्रिया रुद्ररुद्रश्रियासि श्रियास्यसि श्रिया श्रियासि तपस्तमस्तमस्तमोऽसि श्रिया श्रियासि तपस्तमः असि तपस्तमस्तमस्तमोऽस्यसि तपस्तमस्तपसा तपसा तपस्तमोऽस्यसि तपस्तमस्तपसा तपस्तमस्तपसा तपसा तपस्तमस्तपस्तमस्तपसा वज्रबाहो वज्रबाहो तपसा तपस्तमस्तपस्तमस्तपसा वज्रबाहो तपस्तमयति तवः तमः तपसा वज्रबाहो वज्रबाहो तपसा तपसा वज्रबाहो वज्रबाहो इति वज्रबाहो पर्षिणो नः पर्षि पर्षिणः पारं पारं नः पर्षि पर्षिणः पारम् नः पारं पारन्नो नः पारमंहसों हसः पारन्नो नः पारमंहसः पारमंहसों हसः पारं पारमंहसः स्वस्ति स्वस्त्यं हसः पारं पारमंहसः स्वस्ति अंहास स्वस्ति स्वस्त्यं हसोंहास स्वस्ति विश्वा विश्वा स्वस्त्यं हसोंहास स्वस्ति विश्वाः स्वस्ति विश्वा विश्वा स्वस्ति स्वस्ति विश्वा अभीति अभीतिर्विश्वा स्वस्ति स्वस्ति विश्वा अभीतिः विश्वा अभीतिरभीतिर्विश्वा विश्वा अभीतिरपसोरपसोऽभीतिर्विश्वा विश्वा अभीतिरपसः अभीतिरपसोरपसोऽभीतिरभीतिरपसो युयोधि युयोधिरपसोऽभीतिरभीतिरपसो युयोधि अभीतिरित्यभीतिः रपसो युयोधि युयोधिरपसोरपसो युयोधि योधीति युयोधि मा त्वा त्वा मा मा त्वा रुद्ररुद्रत्वा मा मा त्वा रुद्र त्वा रुद्ररुद्रत्वा त्वा रुद्रचुक्रुधाम चुक्रुधाम रुद्रत्वा त्वा रुद्रचुक्रुधाम रुद्रचुक्रुधाम चुक्रुधाम रुद्ररुद्रचुक्रुधामा नमो अभिर्नमो अभिश्चुक्रुधाम रुद्ररुद्रचुक्रुधामा नमो अभिः चुक्रुधामा नमो अभिर्नमो अभिश्चुक्रुधाम चुक्रुधामा नमो अभिर्मा मा नमो अभिश्चुक्रुधाम चुक्रुधामा नमो अभिर्मा नमो अभिर्मा मा नमो अभिर्नमो अभिर्मा दुष्टूति दुस्तूति मा नमो अभिर्नमो अभिर्मा दुष्टूति नमो अभिरिति नमः भिः मा दुष्टूति दुस्तूति मा मा दुष्टूति वृषभ वृषभ दुस्तूति मा मा दुष्टूति वृषभ
दुष्टुति वृषभ वृषभ दुस्तुति दुष्टुति वृषभ मा वृषभ दुस्तुति दुष्टुति वृषभ मा दुस्तुति दुः स्तुति वृषभ मा वृषभ वृषभ मा सहूति सहूति मा वृषभ वृषभ मा सहूति मा सहूति सहूति मा सहूति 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 उन्नो न उदुन्नो वीरान् वीरान् न उदुन्नो वीरान् नो वीरान् वीरान्नो नो वीरान् अर्पय अर्पय वीरान्नो नो वीरान् अर्पय वीरान् अर्पय अर्पय वीरान् वीरान् अर्पय भेषजे भर्भेषजे भीरर्पय वीरान् वीरान् अर्पय भेषजे भीः अर्पज भेषजे भर्भेषजे भीरर्पजार्पज भेषजे भर्भिषक्तामं भिषक्तामं भेषजे भीरर्पजार्पज भेषजे भर्भिषक्तामं भेषजे भर्भिषक्तामं भिषक्तामं भेषजे भर्भेषजे भर्भिषक्तामं त्वा त्वा भिषक्तामं भेषजे भर्भेषजे भर्भिषक्तामं त्वा भिषक्तामन्त्वा त्वा भिषक्तामं भिषक्तामन्त्वा भिषजाम् भिषजान्त्वा भिषक्तामं भिषक्तामन्त्वा भिषजाम् भिषक्तामिति भिषक्तामम् त्वा भिषजाम् भिषजान्त्वा त्वा भिषजाम् शृणोमि शृणोमि भिषजान्त्वा त्वा भिषजाम् शृणोमि भिषजाम् शृणोमि शृणोमि भिषजाम् भिषजाम् शृणोमि शृणोमीति शृणोमि हवे एमभिर्हवते हवते हवे एमभिर्हवे एमभिर्हवते यो यो हवते हवे एमभिर्हवे एमभिर्हवते यः हवे एमभिरिति हवे एमभिः हवते यो यो हवते हवते यो हविर्भिर्हविर्भिर्यो हवते हवते यो हविर्भिः यो हविर्भिर्हविर्भिर्यो यो हविर्भिरवाव हविर्भिर्यो यो हविर्भिरव हविर्भिरवाव हविर्भिर्हविर्भिरवस्तो मे एभिस्तो मे एभिरव हविर्भिर्हविर्भिरवस्तो मे एभिः हविर्भिरिति हविः भिः अवस्तो मे एभिस्तो मे एभिरवावस्तो मे एभिः रुद्रं रुद्रं स्तो मे एभिरवावस्तो मे एभिः रुद्रं स्तो मे एभि रुद्रं रुद्रं स्तो मे एभिस्तो मे एभि रुद्रं दिशीय दिशीय रुद्रं स्तो मे एभिस्तो मे एभि रुद्रं दिशीय रुद्रं दिशीय दिशीय रुद्रं रुद्रं दिशीय दिशीयेति दिशीय ऋदूदर स्वहव स्वहव ऋदूदर ऋदूदर स्वहवो मा स्वहव ऋदूदर ऋदूदर स्वहवो मा सुहवो मा सुहव स्वहवो मानो नो मा सुहव स्वहवो मानाः सुहव इति सुहवाः मानो नो मानो अस्या अस्यै नो मानो अस्यै नो अस्या अस्यै नो नो अस्यै बभ्रुर्बभ्रुरस्यै नो नो अस्यै बभ्रुः अस्ते बभ्रुर्बभ्रुरस्या अस्ते बभ्रुस्सुषिप्रस्सुषिप्रो बभ्रुरस्या अस्ते बभ्रुस्सुषिप्राः बभ्रुस्सुषिप्रस्सुषिप्रो बभ्रुर्बभ्रुस्सुषिप्रो रीरधद्रीरधत्सुषिप्रो बभ्रुर्बभ्रुस्सुषिप्रो रीरधत् सुषिप्रो रीरधद्रीरधत्सुषिप्रस्सुषिप्रो रीरधन्मनायै मनायै रीरधत्सुषिप्रस्सुषिप्रो रीरधन्मनायै सुषिप्रयुति सुषिप्राः रीरधन्मनायै मनायै रीरधद्रीरधन्मनायै मनाया इति मनायै।